बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः लोकत्रयगुरुः श्रीमान् सर्वज्ञः सर्वकोविदः सर्वेशः सर्वदाभीष्टः सर्वजित् सर्वपूजितः अक्रोधनो मुनिश्रेष्ठो नीतिकर्ता गुरुः पिता विश्वात्मा विश्वकर्ता च विश्वयोनिरयो निजः भूर्भुवः सुवरो चैव भर्ता चैव महाबलः पंचविंशतिनामानि पुण्यानि नीतात्मना वसतानन्दभवने विष्णुना कीर्तितानि वै यः पठेत् प्रातरुत्थाय प्रयतः सुसमाहितः विपरीतोऽपि भगवान् प्रीतो भवति वै गुरुः यश्चिनोति गुरुस्तोत्रं चिरञ्जीवेन संशयः बृहस्पतिकृता पीडा न कदाचित् भविष्यति इति गुरुस्तोत्रं सम्पूर्णम्। ॐ श्री गुरुवे नमः। ॐ बृहस्पतये नमः। ॐ हरि ओम।